श्री गणेशाय नमः। अथ श्री देवैः कृतं महाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा। दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका। महाविष्णुध्रुवेशाद्य जगत् उत्पत्ति कारणा मत्स्यावतारी वेदानाम् उद्धाराधार रूपका। सत्यव्रतधराधीशा मत्स्यरूपायते नमः। जया कूपार दैत्यारी सुरकार्य समर्पका। अमृताप्तकरेशाना कूर्मरूपायते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः। धर्मं संस्थापयामास पापं तीर्त्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैत्ताः
श्लेष्मशम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नास्यामि न सन्देहश्चात्र कार्योऽर्णेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारिकामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णुध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः जया कूपार दैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपायते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं तीर्त्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधुर्सभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं
वृणध्वां च वरं मत्तु देवाः परमदुर्लभां ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैत्ताः श्लेष्मशम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नास्यामि न सन्देहश्चात्र कार्योऽर्णेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णुध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः जया कूपारदैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपायते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं पीत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तो दयानिधिः
इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः प्रैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नाशयामि न सन्देहश्चात्र कार्योऽर्णेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारिकामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णुध्रुवेशाद्या जगदुत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः जया कूपारदैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपायते नमः जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी दुष्टशत्रविनाशाय सहस्रकरशत्रवी रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं तीर्त्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ
तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तोदयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधुर्सभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः प्रैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नाशयामि न सन्देहश्चात्र कार्योऽर्णेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्। ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितां। स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा। दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारणा। मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जया कूपार दैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुका गर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी
श्रीमद्दासरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं पीत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नाशयामि न सन्देहश्चात्र कार्योऽर्णेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषा कपिम् ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारिकामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णुध्रुवेशाद्या जगदुत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः जया कूपारदैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपायते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः नारसिंहं वपुः कृत्वा
महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं तीर्त्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः प्रैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नाशयामि न सन्देहश्चात्र कार्योऽर्णेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिं ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगत् उत्पत्तिकारणा
मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः। जया कूपार दैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपायते नमः। जयादिदैत्यनाशार्थाम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्यायते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथेतुभ्यां नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तोदयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधुर्सभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नाशयामि न सन्देहश्चात्र कार्योऽर्णेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषा कपिम्। ते गत्वा देवदेवेशां रमानाथं जगद्गुरुं
विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णो रमेशाद्य महापुरुषपूर्वजा दैत्यारी कामजनका सर्वकामफलप्रदा महावराह गोविन्दा महायज्ञस्वरूपका महाविष्णुध्रुवेशाद्य जगदुत्पत्तिकारणा मत्स्यावतारी वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपायते नमः जया कूपारदैत्यारी सुरकार्यसमर्पका अमृताप्तकरेशाना कूर्मरूपायते नमः जयादिदैत्यनाशार्धाम् आदिसूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपायते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितां बलिं चञ्चलयामास तस्मै वामनरूपिणी दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसी श्रीमद्दाशरथे तुभ्यां नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं पीत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतां नारीजलात्मसु रूपां येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशां स्तुत्वा श्रीपीठवाससां प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवान् उवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसा न रोगा वातिकाः पैत्ताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहीयः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन
स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयां नास्यामि न सन्देहश्चात्र कार्योऽर्णेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुच्चुर्वृषा कपिम्।